હવે હું તમને શ્રીમદ ભગવદ્ ગીતાના 12મા અધ્યાયના શ્લોક જણાવીશ. એવં સતત યુક્તાએ ભક્તાસ્વામ. શ્રી અર્જુન ઉવાચ એવં સતત યુક્તાએ ભક્તાસ્વામ પર્યુપાસતે એ ચાપ્યાક્ષરમ અવ્યક્તમ તેષાં કે યોગવિત્તમા. શ્રી ભગવાન ઉવાચ મય્યાવેશ્યમનો એમા નિત્યયુક્તા ઉપાસતે શ્રદ્ધા પર્યોપેતાસ્તે મે યુક્ત તમામતા. એત્વક્ષરમ નિર્દેશ્યમ અવ્યક્તમ પર્યુપાસતે સર્વત્રગમ ચિંતન ચ કુટસ્થલમ અચલમ ધ્રુવમ. સંયમે નિંદ્રગ્રામમ સર્વત્ર સમબુદ્ધય તે પ્રાપ્નુવન્તિ મામેવ સર્વભૂતહિતે રતા. ક્લેશોદ્રિક્તસ્તેષામ અવ્યક્તાસક્તચેતસામ અવ્યક્તા હિ ગતિ દુઃખમ દેહવદ્ભિરવાપ્યતે. ये तु सर्वाणि कर्माणि मयि सन्न्यसमत्परा अनन्येनैव योगेन माध्यायन्त उपासते तेषामहं समृद्धता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्. मय्येव मन आधत्स्व मयि बुद्धि निवेशय निवशिष्यसि मय्येव अत ऊर्ध्व न संशय अथ चिन्तन समाधातुं न शक्नोषि मयि स्थिरम्. अभ्यासे योगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्य समर्थोऽसि मत्कर्म परमो भव. मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्य शक्तोषि कर्तुं मध्योगमाश्रित. सर्वकर्म फलत्याग ततः कुरु यतात्मवान्. श्रेयो हि ज्ञानमभ्यासात् ज्ञानं ध्यानं विशिष्यते. ध्यानात् कर्म फलत्याग स्तागान् शान्तिरनन्तरम्. अद्वेष्टा सर्वभूतानां मैत्र करुण एव च. निर्ममो निरहंकार समदुःख सुखक्षमी. संतुष्ट सततं योगी यतात्मा दृढनिश्चय. मर्पित मनोबुद्धिर्यो मद्भक्त समे प्रिय. यस्मानो द्विजते लोको लोकानो द्विजते च य. हर्षामर्ष भयोर्वेगे मुक्तो यस्य च मे प्रिय. अनपेक्ष सुचिर्दक्ष उदासीनो गतव्यथ. सर्वारंभ परित्यागी यो मद्भक्त समे प्रिय. यो न नश्यति न द्वेष्टि न शोचति न काक्षति. शुभाशुभ परित्यागी भक्तिमान्य समे प्रिय. समशत्रौ च मित्रे च तथा मानापमानयो. शीतोष्ण सुख दुःखेषु समसग्ग विवर्जित. तुल्य निन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित्. अनिकेत स्थिरमर्तिर्भक्तिमान् मे प्रियो नर. ये तु धर्मामृतमिन्दं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्ते तेव मे प्रिया. भक्तियोग नामनो 12मो अध्याय समाप्त. 15मो अध्याय. श्री भगवान उवाच ऊर्ध्वमूलमधर्शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. अधशोर्ध्वं प्रसृतास्तस्य शाखा गुण प्रवृद्धा विषय प्रवाला. अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. न रूपमस्येह तथोपलभ्यते नान्तो न चार्दी न च सम्प्रतिष्ठ. अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा. तत्पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय. तमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रसृता पुराणी. निर्माणमोह